ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ आदित्यद्वादशनामस्तोत्रम्। आदित्यः प्रथमं नामम्, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तम्, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हर्गश्वश्च, अष्टमं तु विभावसुः, नवमं दिनकृतं प्रोक्तम्, दशमं द्वादशात्मकः, एकादशं त्रयी मूर्तिर्, द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति, ददृपुष्टहरं चैव, दारिद्र्यं हरते ध्रुवम्, सर्वतीर्थकरं चैव, सर्वकामफलप्रदम्, यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च।